రాజదర్పం ఉండే, రాజుల యొక్క దర్పం ఉండే, రాజుల యొక్క నైపుణ్యం ఉండే క్షత్రియ భవన్ని అద్భుతంగా మీరు నిర్మించండి. నిర్మాణానికి అవసరమైన స్థలాన్ని ప్రభుత్వం వైపు నుంచి ఇచ్చే బాధ్యత నాది, దాన్ని అద్భుతంగా నిర్మించే బాధ్యత మీది. మళ్ళీ ఆ రోజు భవనం నిర్మించినాక మళ్ళీ మీతో ఆత్మీయ సమ్మేళనం ఏర్పాటు చేసి మళ్ళీ మీతో నా ఆలోచనలను పంచుకొని ఏమి కావాలన్నా మీకు రాష్ట్ర ప్రభుత్వం అండగా ఉంటుంది అని మళ్ళీ ఆ రోజు మనం కలుసుకుందాం. ఈరోజు గచ్చిబౌలి స్టేడియంలో కలుసుకుందాం. మళ్ళీ ఆత్మీయ సమ్మేళనం క్షత్రియ భవన్లో ఏర్పాటు చేసుకొని అందులో కలుసుకుందామని మీకు అందరికీ తెలియజేస్తూ ఈ కార్యక్రమాన్ని ఇంత అద్భుతంగా విజయవంతం చేసిన నిర్వాహకులకు, ఎందుకంటే చాలామంది కష్టపడితే తప్ప ఈ కార్యక్రమం విజయవంతం కాదు. कामेश्वरो वैश्रवणो दधातु कुबेराय वैश्रवणाय नमः। शोभयन्ते मुखं मम मुखगं हि मम शोभय भूयागो सञ्च भगं गुरु यामाहरज्जमदग्निश्रद्धायै कामायाम्यै इमां दाविनह्येऽहं भगेन सह वर्चसा। ब्रह्मणो वेदामृतेनावृताम्बुरीं तस्मै ब्रह्म च ब्रह्मा च आयुःकीर्तिं प्रजां ददुः। ब्राह्मणो वै सर्वा देवताः यावतीर्वै देवता ब्राह्मणे वसन्ति। वेदविद्यो दिवे दिवे नमस्कुर्य नास्त्रीलङ्कीर्तये देता एव देवताः प्रीणात्। पर्याप्या अनन्तरायाय सर्वस्तोमातिरार्त्रवुत्तममहद्भवति सर्वस्याप्यै सर्वस्यतिथ्यै सर्वमेव तेनाप्नोति सर्वो जयति। वर्धमानयत्यविनिगमो भवति शतमिति शतं दीर्घमायुः शतमेनमेव शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः। आयुर्दाग्ने हविषादिशानाघृतप्रतीका घृतया निरेधि घृतं पीत्वा मधचारुगौयौ पितेव पुत्रभिरक्षतादिमो शतमानं भवति शताय पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिदिश।